नमस्कारः मम नाम अर्चना ज्योयस् नृत्यकलाविदा अहम् चित्रनटी अपि संस्कृतप्रेमी अपि पत्राचार संस्कृत पाठाध्ययनेन मम संस्कृत ज्ञानं वर्धमानमस्ति संस्कृत भारती मल्लेश्वर भागस्य छात्रा अहम् संस्कृताध्ययनेन संस्कृति परिचयोपि भवति आत्मसंतोषमपि भवति अहम् केवलं भरतनाट्य कलाविदा न संगीतमपि अभ्यस्यन्ती अस्मि संगीताभ्यास समये साहित्य विषये संदेह निवारणं भवति शिक्षकैः एवं संस्कृत विषये जिज्ञासा अधिका भवति चलनचित्रे अभिनयं क्रियमाणायाः मम संभाषणे उच्चारणा सामर्थ्यं स्पष्टता च अधिका जाता मम विज्ञापनं एवम् अस्ति सर्वे स्वस्वक्षेत्रे कृषिं कुर्वन्तः संस्कृतस्य अध्ययनं कुर्वन्तु महदानन्दं प्राप्नुवन्तु च जयतु संस्कृतं जयतु भारतम्।